नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अनन्तपुरी वैद्यकीयकलालये शस्त्रक्रियायाः स्थगनम् अन्वेष्टुं सर्वकारेण चतुरङ्गसमितिः नियुक्तः इति स्वास्थ्यमन्त्री श्रीमती वीणा जॉर्ज प्रस्तौति स्म। यूरोलॉजी विभागे एव शस्त्रक्रियायाः स्थगनम् अजायत इति यूरोलॉजी विभागमेधावी श्री हारिस् चिरक्कल आरोपणं कृतवान् आसीत्। शस्त्रक्रियोपकरणानि श्वः लभेत इति वाग्दानं कृते सति शस्त्रक्रियायाः पुनरारम्भः आगामिनि दिनेषु भविष्यतीति डॉक्टर हारिस् चिरक्कल रोगिणः न्यवेदयत्। डॉक्टर हारिस् चिरक्कल सत्यसन्धः कर्मकरः भवति इति डॉक्टर वीणा जॉर्ज प्रस्तौत्। इस्रायेल राष्ट्रस्य सयनिस्ट् संघः भारतराष्ट्रस्य राष्ट्रीय स्वयंसेवक RSS संघश्च युगलौ इति श्री पिनराई विजय महोदयः प्रस्तौत्। SFI अखिल भारतीय सार्वजनीन सम्मेलन वेदिकायामेव श्री पिनराई विजय महोदयः एषा प्रस्तावना अकरोत्। SFI प्रस्थानस्य अखिल भारत अध्यक्षस्थाने केरलीयः आदर्श M सजी महोदयः, कार्यदर्शिस्थाने श्रीजन भट्टाचार्य महोदयश्च नियमितौ स्तः। 87 केन्द्र निर्वहण समिति अंगानि च नियमितानि सन्ति। दिल्ली राज्ये जनहित नियम कलाशालायाम् अन्तिम छात्रः आदर्श M सजी केरल राज्ये कोल्लम जिलायां चातन्नूर स्वदेशी भवति। इतिहास विषये बिरुदानंतर बिरुदधारी भवति। कार्यदर्शी श्रीजन भट्टाचार्य महोदयश्च। धन्यवादः।